పూజ్యులు శ్రీ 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 శంకర విజయేంద్ర సరస్వతి స్వామి వారికి శతకోటి నమస్సులు. ఆశ్వీజ మాస శరణవరాత్రిలో భాగంగా సాంప్రదాయ పాఠశాల విద్యార్థులు అమ్మవారి కీర్తనలు సమర్పిస్తున్నారు.
వైద్య
विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताय मुग्धा मुहुर्विदधति वदने मुरारे प्रेमद्रवा प्रणिहितानि गतागतानि मालादृशोन्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाय आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमणिवेशमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यैव मे मम भुजङ्गशयाङ्गनायाः बाह्वन्तरे मधुजितश्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतो विकटाक्षमाला कल्याणमावहतु मे कमलालयाय कालाम्बुदालिललितोरसिकैटभारे धाराधरे स्फुरति या तटिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यवाजि मधुमादिनि मन्मथेन मय्यापतेतदिह मन्दरवीक्षणात् मन्दालसञ्चमकरालय कन्यकायाः विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्थम् इन्दीवरोदर सहोदरमिन्दिराय इष्टाविशिष्टमतयोऽपि ययादयाद्रदृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रहृष्टकमलोदरदीप्तिनिष्ठं गृहीष्ट मम पुष्करविष्टराय गद्यादयानुपवनो द्रविणाम्बुदारा अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे गद्यादयानुपवनो द्रविणाम्बुदारा अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म कर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्बुवाः वीर्देवदेति गरुडध्वज सुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै
उपासनाविधिः सेवकस्य सकलार्थसम्पदः सङ्करोति वचनागमानसैः